प्राणे नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च संस्कृतवार्ताः श्रोतुं सम्प्रति वार्ताः श्रूयन्ताम्। अन्तिमस्तरस्य मतदानं सम्पन्नम्। पटना भारतस्य लोकसभा निर्वाचनस्य सप्तमस्तरस्य अन्तिमचरणमतदानं शनिवासरे सम्पन्नम्। सप्तराज्यानि तथा केन्द्रशासित प्रदेशान् आहत्य 57 क्षेत्राणां मतदातारः स्वाधिकारम् अचालयन्। सायं 5:15पर्यन्तं 55% मतदानम् अभवत्। कुतूहलेन निरीक्ष्यमाणाय हिमाचल प्रदेशस्य मंडी क्षेत्रे मतदानं सम्पन्नम्। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः, बिहारस्य लालू प्रसाद यादव इत्यादयः पत्नी राबड़ी देवी प्रमुखाः मतदानम् अकुर्वन्। उत्तर प्रदेशस्य 13, पंजाब 13, बिहार 8, हिमाचल प्रदेश 4, झारखंड 3, पश्चिम बंगाल 8, ओडिशा 6 क्षेत्रेषु इति मतदानं सम्पन्नम्। श्रोतारः अग्रे सरामः। लोकसभा निर्वाचने 64.2 कोटि मतदान। नवदेहली मुख्य निर्वाचन आयुक्त राजीव कुमार एतत् लोकसभा निर्वाचनस्य अंक संख्याकान् प्राकटयत्। एतस्य वृत्तानुसारं सप्तमचरणे प्रचलिते निर्वाचने 4 लाख वाहनानि 35,100 विशेष रैल यानानां सञ्चरणं च सञ्जातम्। अस्मिन् निर्वाचने निर्वाचन नीति संहितायाः उल्लङ्घने 95,400 आपादनानि पञ्जीकृतानि। तन्मध्ये 90% अधिक प्रकरणानां विचारणा अभवत्। उन्नतनायकेभ्यः एतद्विषये आक्षेपपत्राणि निर्वाचनायोगेन सम्प्रेषितानि। कांश्चन विरुध्य प्रथमसंशोधनवृत्तानि पञ्जीकृतानि। पारदर्शक निर्वाचन प्रक्रियायै उन्नताधिकारिणां स्थानान्तरणं कृतम्। नीति संहितायाः कार्यान्वित समये सर्वाभिवृद्धिपर स्थगितानि आसन्। 95तः 98% इति योजनाभ्यः आवेदन प्राप्त दिनद्वये निर्वाचनायोगः अनुमतिं प्रादात्। कृतक मतदानं बृहत् प्रमाणे नियन्त्रितम्। एतत् निर्वाचने सिन्थेटिक कृतक बुद्धिमताभ्यां रचित विषयाः स्वीकृताः। मतगणनायाः प्रक्रिया संपूर्णतया दृढीकृता भवति। बहुपक्ष नियोगैः प्रस्तुताः सर्वाः समस्याः परिहृताः। निर्वाचनानंतर परिशीलनार्थं भारतीय निर्वाचन व्यवस्था सहकरोति च। अद्य निर्वाचन मतगणना भवति। प्रिय श्रोतारः अग्रे सरामः। लोकसभा निर्वाचने 64.2 कोटि मतदानं। नवदेहली मुख्य निर्वाचन आयुक्त राजीव कुमार एतत् लोकसभा निर्वाचनस्य अंक संख्याकान् प्राकटयत्। एतस्य वृत्तानुसारं सप्तचरणे प्रचलिते निर्वाचने 4 लाख वाहनानि 35,100 विशेष रैल्यानानां सञ्चरणं च सञ्जातम्। अस्मिन् निर्वाचने निर्वाचन नीति संहितायाः उल्लङ्घने 95,400 आपदनानि पञ्जीकृतानि। 95,400 आपादनानि पञ्जीकृतानि। तन्मध्ये 90% अधिक प्रकरणानां विचारणा अभवत्। उन्नतनायकेभ्यः एतद्विषये आक्षेपपत्राणि निर्वाचनायोगेन सम्प्रेषितानि। कांश्चन विरुध्य प्रथमसंशोधनवृत्तानि पञ्जीकृतानि। पारदर्शक निर्वाचन प्रक्रियायै उन्नताधिकारिणां स्थानान्तरणं कृतम्।
नीति संहितायाः कार्यान्वित समये सर्वाभिवृद्धिपर कार्याणि स्थगितानि पंचनवतितः अष्टनवति योजनाभ्यः आवेदन प्राप्तो दिनद्वय निर्वाचन आयोग अनुमतिं प्रादात्। कृतक मतदानं बृहत् प्रमाणे नियन्त्रितम् एतत् निर्वाचने सिंथेटिक कृतक बुद्धिमत्ताभ्यां रचित विषयाः स्वीकृताः। मतगणनायाः प्रक्रिया सम्पूर्णतया दृढीकृता भवति। बहुपक्ष नियोगैः प्रस्तुताः सर्वाः समस्याः परिहृताः। निर्वाचनानंतर परिशीलनार्थं भारतीय निर्वाचन व्यवस्था सहकरोति च। अद्य निर्वाचन मतगणना भवति। श्रोतारः अग्रे सरामः। अरुणाचले भाजपा सिक्किम राज्ये एसकेएम ईटानगरं लोकसभा निर्वाचनेन सहैव विधानसभा निर्वाचनम् ईशान्य राज्ययोः सिक्किम अरुणाचल प्रदेशयोः समभवत्। उभयत्रापि एतावत्कालं प्रशासनं कृतवन्तौ। एसकेएम पक्षः भारतीय जनता पक्षस्य जयं प्राप्तवन्तः। प्रशासनं विरुद्ध आक्षेपान् निवार्य स्वस्थानम् उभौ पक्षौ आरक्षता। अरुणाचले 6 स्थानानां मध्ये भारतीय जनता पक्षः 46 स्थानेषु विजयं प्राप्नोत्। सिक्किम राज्ये 32 क्षेत्राणां मध्ये प्रशासन आरूढ सिक्किम क्रांतिकारी मोर्चा 31 स्थानानि प्राप्नोत्। कांग्रेस पक्षः एकमपि स्थानं नाप्नोत्। श्रोतारः अग्रे सरामः। अरविन्देन प्रत्यागमनं नवदेहली देहलीम् अद्य प्रकरणे बन्धितः भूत्वा लोकसभा निर्वाचन कारणेन प्रतिभूत्वं प्राप्तवान्। आप नायकः देहली मुख्यमंत्री अरविंद केजरीवाल भानुवासरे तिहार कारागृहं प्रत्यागच्छत्। निर्वाचन प्रचारे आनुकूल्याय सर्वोच्च न्यायालयः 21 दिनात्मकं मध्यान्तरं प्रतिभूत्वं दत्त्वा द्वितीये दिनाङ्के कारागृहं प्रति आगन्तुम् असूचयत्। एतन्मध्ये अनारोग्य निमित्तं सः पुनः अवधेः विस्तरणाय आवेदनं प्रादात्। तद्विचारणा जून 5 दिनाङ्के भविष्यति इति केजरीवाल भानुवारे पुनश्च कारागृहं प्राविशत्। श्रोतारः अग्रे सरामः। अष्टमण्डलेषु महती वर्षा बेंगलुरु वर्षारंभ समये राज्ये नैकत्र वर्षार्भट्टे प्रवृत्ता। कर्णाटकस्य राजधानी बेंगलुरु चिक्कमंगलुरु मंडले संयोज्य अष्टाधिकमण्डलेषु वर्षा सञ्जाता। राजधान्यां बेंगलुरु नगर्यां सायं वर्षा भूत्वा अवनत प्रदेशेषु जलप्रवेशेन गृहेभ्यः हानिः समजायत। महद्वायुना 15 वृक्षाः धरालिङ्गनम् अकुर्वन्। एकं लोकयानं जले संलग्नं सत् तत्रस्थाविंशाधिकाः प्राण अपायात् मुक्ताः। रामनगरं श्रृंगेरी चिक्कमंगलुरु मंडलेषु वर्षोपलावृष्टे सञ्जाता। मधुगिरौ अशन्यघातात् ऑटोमोबाइल आपणस्य संग्रहागारो दग्धो भूत्वा 8 लक्षाधिक रूप्यक मूल्ययुत वस्तूनि प्रणष्टानि इति ज्ञायते। कुत्रापि प्राणहानिः न सञ्जाता। श्रोतारः सरामः। अंबानी अपेक्षया श्रीमान अदानी नवदेहली अदानी समूहाय मुख्यः गौतम अदानी 9.2 लाख कोटि स्वत्वेन पुनश्च एशिया खंडस्य आद्यः धनिक सञ्जाति ब्लूमबर्ग बिलियनेयर इंडेक्स असूचयत्। अदानी याजमान्यस्य कंपनी भागांश मूल्यं वर्धितमिति रिलायंस समूहसंस्थायाः मुकेश अंबानीं पृष्ठतः कृत्वा अदानी भारत एशियायाः प्रथमस्थानीयः धनिकः सञ्जातः। विश्वस्तरे 11 स्थानम् अदानी प्राप्नोत्। श्रोतारः अग्रे सरामः। मे मासस्य वेतनम् अदात् नवदेहली आर्थिक संकष्टेन बाधिता ख्यात एडटेक संस्था बायजूस कंपनी स्वोद्योगिभ्यः मे मासस्य वेतनं मासिक व्यवहार संग्रह प्रक्रियायाम् अकरोत् इति संस्थायाः निकटमूलेन ज्ञातम्। गतवर्षे एडटेक संस्थायाः संस्थापकः उद्योगिनां वेतन प्रदानाय ऋणस्य वृद्ध्यर्थं गृहं वित्तकोषे निक्षेपरूपेण
अस्थापयत्। हिंदू मुस्लिम विवाहो सिंधु भोपाल। मुस्लिम पुरुष हिंदू महिलयोर्विवाह मुस्लिम वैयक्तिक न्याय नियमस्य अनुसारम् असिंधु इति मध्य प्रदेशस्य उच्च न्यायालयः महत्वभूतं निर्णयं प्रादात्। एवं विवाहे कृतेपि मुस्लिम न्याय नियमानुसारं सक्रमानुसारी इति न परिगण्यते इति न्यायमूर्तिना गुरुपाल सिंह अहलुवालियायुक्तं पीठमसूचयत्। महमदीय नियमानुसारम् अग्नि आराधिका वा मूर्ति पूजिका वा युवती ही अस्ति चेत् तया सा मुस्लिम युवकस्य विवाहः असिन्धुर्भवति। विशेष विवाह नियमानुसारम् एषः विवाहः पंजीकृतोऽपि सः क्रमबद्ध विवाहो न भवति इति प्रकरणे अभिप्रायः प्रकटितः। मुस्लिम वैयक्तिक नियम निर्बंधयुताः विवाहाः विशेष विवाह नियमे विवाहितः चेदपि सः न्याययुतो न भवति। निर्बन्धरहितः सम्बन्धयुताः केवलं विशेष विवाह नियमानुसारं विवाहिताः भवितुमर्हन्ति। मुस्लिम पुरुषः हिंदू युवतिश्च विशेष विवाह नियम रीत्या विवाहितौ भूत्वा पञ्जीकरणं कुरुतः। परम् उभौ अपि धर्म परिवर्तनं न कुरुतः। पंजीकरणार्थम् अर्हतायां प्राप्तायां ताभ्यां पंजीकरण संदर्भे रक्षणं प्रदातव्यम् इति न्यायवादिनः प्रार्थयन्तः। परम् आरक्षक भद्रता न शक्यते इति उच्च न्यायालयः आवेदनाम् एतां निराकरोत्। श्रोतारः अग्रे सरामः। जीव बीमा निगम धनिकः नवदले भारतीय जीव बीमा निगमस्य आहत्य स्वत्वं 50 लक्ष कोटि अतिशेते। एतत् पाकिस्तानस्य जीडीपी अपेक्षया द्विगुणितम् इति परिभाव्यते। भागांश विपण्याम् एलआईसी स्वमूल्यम् असूचयत्। तत्तु गतवर्षस्य अपेक्षया 16% परिमाणे वृद्धिं गतम्। एतेन आहत्य 51 अर्थात 51 लक्ष 21,000 88,000 कोटि रूप्यकाणि प्राप्नोत्। गतवर्षे एतत् 43 लक्ष कोटिः आसीत्। 24तमे आर्थिकवर्षे एलआईसी 40,670 कोटि रूप्यकाणां लाभं प्राप्नोत्। पाकिस्तानस्य जीडीपी मूल्यं 28 लक्ष कोटि रूप्यकाणि। भारतम् आर्थिकरीत्या सुदृढं चेत् पाकिस्तानं ऋणावर्ते पतितं भूत्वा संकटम् अनुभवत् अस्ति। इंधन समस्या, आहार वितरणम् इत्यादि सह राजकीय स्थिरतापि पाकिस्तानं पीडयन्ती वर्तते। पाकिस्तानस्य आर्थिक दुःखी स्थिति विषये अंतर्राष्ट्रीय आर्थिक संस्थापि आतंकं व्यक्तकरोत्। श्रोतारः अग्रे पठामः शृणुमः अग्रे। विश्व चषक T20 क्रीडायां नमीबिया विजेता बारबोडास विश्व चषक मल्लकन्दुक क्रीडायां तृतीय स्पर्धायाम् ओम नग्नं विरुध्य नमीबिया गणः श्रेष्ठ प्रयासे सुपर ओवर इति अद्भुत जयम् असाधयत्। नमीबिया गणः श्रेष्ठ प्रयासे 21 धावनं समार्जयत्। ओमन् गणः 9.4 प्रयास 91 धावनम् अर्जयित्वा सर्वपतनं प्राप्नोत्। श्रोतारः अग्रे सराव। संस्कृतं सर्वैरपि पठनीयं। प्रतिमासं 20 दिनात्मक आवासीय प्रशिक्षण वर्गः राष्ट्रीय संस्कृत संस्थानेन आयोज्यते। तथैव इदानीम् उत्तर प्रदेश संस्कृत संस्थानेन मे मासे आयोजितम् आसीत्। तत्र मुख्य वक्तृरूपेण डॉक्टर उदयन हेगड़े वर्यो आगतः आसीत्।
सोद्बोधने महोदयेनोक्तं प्राचीनानि निखिलानि शास्त्राणि पुराणानि वेद वेदांगानि ज्ञातुं संस्कृत भाषा अवश्यं सर्वैरपि पठितव्या। संस्कृत भाषा आधुनिक काले वृत्तो अपि आगच्छेत् तथा प्रयास करणीयः तथा च अस्माकं पुरातन ज्ञानस्य पुनः अन्वेषणं बोध परिज्ञानम् आवश्यकं वर्तते। एतदर्थं संस्कृतेन आवश्यकी अस्ति इति कार्यक्रमेऽस्मिन् उत्तर प्रदेश संस्कृत संस्थानस्य प्रमुख सचिव जितेंद्र कुमार निदेशक विनय श्रीवास्तव सर्वेक्षक श्रीमान भगवान वर्य प्रशिक्षण प्रमुख सुधिष्ठ मिश्र प्रशिक्षण समन्वयका धीरज मैठानी दिव्य रंजन राधा शर्मा च उपस्थिताः आसन्। कार्यक्रमस्य संचालनं संस्थानस्य प्रशिक्षकेन दिवाकर मणि त्रिपाठी वर्येण कृतं। धन्यवादं पंकज शर्मा समार्पयत्। श्रोतार अग्रे सराम। प्रज्वलो विमान स्थाने निगृहीतः। बेंगलुरु भूतपूर्व प्रधानमन्त्रिणा श्री देवगौडस्य पौत्रः भूतपूर्व मन्त्रिणा रेवणस्य पुत्रः स्वयं सांसद प्रज्वलो जर्म निर्देशात् गत मासे 31 दिनाङ्के प्रागे बेंगलुरु नगरं प्रत्यागतः। विमानस्थाने एव विशेषारक्षकैः निगृहीतः। स्त्रीमानभङ्गस्यारोपः तस्य शिरसि वर्तते। मासात् पूर्वं विदेशं गतः सः कदा स्वदेशम् आगमिष्यति इति आरक्षकाः निरीक्षन्ते स्म। प्रज्वलस्य बन्धनं स्यात् तस्य तीव्रविचारणा स्यात् तीक्ष्णो दण्डः शीघ्रं तस्योपरि निपतेत् इत्याग्रहं कुर्वाणाः स्त्रियः हासननगरस्य वीथीषु घोषयात्राम् अकुर्वन्। लोकसभा निर्वाचने प्रज्वलोपि स्पर्धे जनाः तस्मै मतानि दत्तवन्तो। नवेति जून मासस्य 4थे दिने ज्ञायते। विजये प्राप्तोपि तस्य बन्धनम् अनुवर्तयिष्यते इति केचन वदन्ति। श्रोतारग्रे सराम। जम्मू बालिकायाः प्रतिभा अमेरिकास् गॉट टैलेंट इत्याख्ये अमेरिका दूरदर्शन कार्यक्रमे विश्वस्य नाना भागेभ्यः जनाः भागं वहन्ति। सद्यः आर्शिया शर्मा नामिका जम्मू प्रदेशस्य बालिका नृत्य कार्यक्रमे भागं निरुध्य सर्वनिर्णायकेषु विस्मयम् उदपादयत्। श्रोतारः अग्रे सरामः। श्रोतारः अद्यतनीयः वार्ताः सर्वाः समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं जयतु भारतं। नमो नमः।